स्वधाय नमः, स्वधाय नमः, स्वधाय। जय मिथिला। ओम हविष्य। जय मिथिला। हम टिंकू झा। देखियौ, मिथिलामे पितरके जे जल दै छथिन और पितर पक्षमे, पितर पक्षमे पितरके जे जल दै छथिन, अहाँ सबके हम देखाबऽ चाहै छी। एतऽ पंडीजी सेहो बैसल छथिन पोखरिमे। और देखियौ, पोखरिमे जल स्वधाय नमः, स्वधाय नमः मंत्र के द्वारा देखियौ, जिनकर भऽ गेल छनि कुश लऽ कऽ तैयार। स्वधाय नमः, स्वधाय नमः, स्वधाय नमः। ओम आचाप्याय। देखियौ, तिल छै। जलन्तेभ्यः स्वधाय नमः, स्वधाय नमः, स्वधाय नमः। ओम जमाय नमः, ओम जमाय नमः, ओम जमाय नमः, ओम जमाय नमः। ओम धर्मराजाय नमः, ओम धर्मराजाय नमः, ओम धर्मराजाय नमः, ओम धर्मराजाय नमः। ओम मृतवे नमः, ओम मृतवे नमः, ओम मृतवे नमः, ओम मृतवे नमः। ओम कालाय नमः, ओम कालाय नमः, ओम कालाय नमः, ओम कालाय नमः। ओम अंतकाय नमः, ओम अंतकाय नमः, ओम अंतकाय नमः, ओम अंतकाय नमः। ओम व्यवस्वताय नमः, ओम व्यवस्वताय नमः, ओम व्यवस्वताय नमः, ओम व्यवस्वताय नमः। ओम सर्वभूतक्षाय ओम सर्वभूतक्षाय नमः, ओम सर्वभूतक्षाय नमः, ओम सर्वभूतक्षाय नमः। ओम उदुम्बराय नमः, ओम उदम्बराय नमः, ओम उदम्बराय नमः, ओम उदम्बराय नमः। ओम दधनाय नमः, ओम दधनाय नमः, ओम दधनाय नमः, ओम दधनाय नमः। ओम नीलाय नमः, ओम नीलाय नमः, ओम नीलाय नमः, ओम नीलाय नमः। ओम परमेष्ठे नमः, ओम परमिष्ठिये नमः, ओम परमिष्ठिये नमः, ओम परमिष्ठिये नमः। ओम विकोदराय नमः, ओम विकोदराय नमः, ओम विकोदराय नमः, ओम विकोदराय नमः। ओम चित्राय नमः, ओम चित्राय नमः, ओम चित्राय नमः, देखियौ, ओम चित्राय जिनकर नमः। सबके भऽ चुकल छै ओ स्नान कऽ कऽ ओम चित्रगुप्ताय नमः, ओ ओम चित्रगुप्ताय निकलि रहल नमः, छै। ओम चित्रगुप्ताय नमः। ओम ओम चतुर चतुर दशेते दशेते जमाः जमा स्वस्थ स्वस्थ कुर्वन्तु कुर्वन्तु तर्पिता तर्पिता। आ पितर के हाँ, ओम आ पहिले पितर औता तखन ने पितर के आब आबऽ वाला पितर जे औता तिनकर मंत्र। ओकर करियौ ने। ओम ओम आगच्छन्तु आगच्छन् मे पितरं मे पितरं इमं गृहं इमं गृहं तपोञ्जलिं तपोञ्जलिं। ओम अद्य ओम अद्य वसगोत्रा वसगोत्रा पिता पिता हरिश्चंद्र शर्मा तृप्तामिदं सतिलं जलं तस्मै स्वधा तस्मै स्वधा तस्मै स्वधा। ओम अद्य वसगोत्रा पितामहो पितामहो श्याम सुंदर शर्मा तृप्तामिदं सतिलं जलं तस्मै स्वधा तस्मै स्वधा तस्मै। देखियौ, ई मिथिला के छै कल्चर। और सब पितर जे नहि छथिन एहि दुनियामे, हुनका पितर पक्षमे जल देल जाइ छनि। ई हमर सबके मिथिला ओम अद्य और भारत के ई संस्कृति छै। और मिथिलामे एकर बहुत बड़का मानल गेल छै, जे अहाँके हम दिखाबऽके कोशिश करै छी। और अहाँ सब पुनः जे छै हम दोसर वीडियोके साथ फेर नया लऽ कऽ किछु आयब। जय मिथिला। पितामहो।